तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः तस्वितुर्वरेण्यं भार्गदेवस्य धीमहि धियो न प्रचोदयात् ओम भूर्भुवः स्वः